जो श्रवण मनन ध्यान निपुणः स्वयं तेन्यस्तीर्णा न खलु करुणः तेषु करुणा भवेलीने धीहीने मयि मनन हीहीने न करुणा कथम नाथ ख्यातस्तमसि करुणः सगर्यति महिमना पारं ते परम विदुषो ये दिसदृशी सुतुतिर्ब्रह्मादीनाम् अपि तद्वसन्न त्वयि गिरः अथा वाचा सरिवः स्वमति परिणामां वदीग्रनन् Today is Mahashivratri, 24th February 2017. We are celebrating this auspicious day, Kashmiri Pandit's way. सकशी स्तुतैः कतिविदगुणः कैसी विषयः पदे त्वर्वा चिह्ने पतचिन्मनः कहस्यन वचः मधुस्फीता वाचा परमम् अमृतं निर्मितवत् तब ब्रह्मन् किं वा कपिसुरगुरुर्वेस्मै पदम् मम तेतां वाहनिं गुणकथन पुण्येन भवतः पुनामि तीर्थेऽस्मिन् पुरमथन बहुधीर्व्यवसिता तवैश्वर्यं यः तज्जगत् उदयराक्षा प्रलयीकृत त्रयीवस्तु व्यसितं तिसृषु गुणभिन्नास्तनुषु अभज्ञानाम् अस्मिन् वरदरम् निहीयाम् अरमणिम् विहन्तुं व्यारोषिं विदधत् यः हि के जडलिया किमिहा किं कायः सकल किं उपायस्त्रभुवनम् किमादारो धाता सृजति किं उपादानम् इति च अतर्क्यैश्वर्ये तो यनवसर दुषितो हत दियः कुतर्कोऽयं काञ्चिन् मुखरयति मोहायि जगता अजन्मानो लोकः किम् यौवन्तोऽपि जगता अधिष्ठाता रमः किं बहुविधिरनहद्रेति भवति अनीशो वा कुर्याद् भुवन जनने कः परिकरो यतो मंदास तां प्रेत्यमरवर संशेरत इमे त्रिसांख्यं योगः पशुपतिमतं हि वैष्णवम् इति प्रभिन्ने प्रस्थाने परमिदम् अधः पथ्यम् इति च रुचिना वै चतुर्यात् ऋजुकुटिल नाहन्ना पथुजुषा नामेको गहिम्यस्तमसि पै सहमार्णव इव मुहुक्षाखा तांगं परशुरजिनं बाष्मफनिना कपालं चेतिया तव वरदतं त्रोपकरणं सुरास्तां तां रेद्यं ददति तु भवः ब्रो प्रणीहिता न हि स्वात्मा रामं विषयमृग तृषीणः भ्रमयति ध्रुवं कश्चित् सरेवं सकलमपरहस्तु ध्रुवमिदम् पुरो द्रव्या द्रौवे जगति गदति व्यस्त विषये समस्तेपे तस्मिन् पुरमथन तैर्विस्मित इव सुत्वञ्जेहे मेहे त्वा न खलु ननु दृष्टा मुखरता
तवैश्वर्यं यतेनात्यथोपरि विरिञ्चो हरेरधः परिचेतुं यः तौ अनिलमनिलहस्तं देवपूषः ततो भक्ति सहदा बरगुरु गृणतेभ्यां गिरीशीय स्वयं तस्ते ताभ्यां तव किमनुगृहीति न फलति अयतनाथा सहाद्ये त्रिभुवनम् अवैरव्यतिकरम् दशास्यो यत् बाहुन् अव्रतरन् कुण्डो परेवशम् शिरः पद्मा श्रेणी रचित चरणाम्बोरुहबले शिथ्रायास्त्वत्